जगति दैनो यस्य विशिखं प्रपश्यन्मीशत्वामितरसुरसाधारणमधु स्मरस्मर्तव्यात्मा नहि वशिषुपर्यत्परिभवम् महीपालाघातात् प्रजति सहसा संशयपरम् पदं विष्णुधाम्यं भुजपरिधरो जगद्रक्षायैनं घटसि वामैव चित्ता जगद्दीपाकारं जलधिवलयं तेन कृतमीत्यनेनैवोन्नेयं कृतमहिमदेव्यं तव रथाक्षोणीयन्तं शतधृतिनगेन्द्रो धनुरथो रथाङ्गे चन्द्राकौ रथचरणपाणिरतिः विकक्षोस्ते भूयं त्रिपुरतुममाडं वरविदे विधेयै क्रीडन्त्यो न खलु परतं प्राप्तहुतियम् परिणतिमसौलभ्यवपुषां त्रयाणां रक्षायै त्रिपुरहर्षाकर्तिशतताम् त्वमसि फलयोगे तद्भुवतां स्वकर्म प्रध्वस्तं फलति पुरुषाराधनमुखे वनस्त्वं सम्प्रेक्ष्य ततु फलदानप्रतिभुवं श्रुतौ श्रद्धां दत्त्वा श्रुतपरिकरः सर्वसुतनम् रक्षो दक्षं प्रभुपतिरधीशस्तनुकृतां ऋषीणामाद्विज्यं शरणदसदस्यासुरगणां क्रतुभेषस्पत्तत् क्रतुफलविधानोऽन्यसनिनो ध्रुवं कर्तुं श्रद्धा विधुरमभिचाराय किमथा प्रजानाथं नाथं प्रसवमभितं स्वानुहितरं प्रदं रोहिभूतां श्रियमहिषुभूष्यस्य वपुषा धनुष्पाणिव्यालं शिवमपि सपत्साकृतमहं समन्तं देव्यामि यजति न मृगौ व्याधरगतम् स्वलावण्यासंसा कृतधनुषमन्नाय पुरः
तत्तत्त्वं वयमिनतु यत्त्वं न भवसि शिवलोके रुद्रतुल्यस्तथात्र प्रचुरतर
महेशान्ना परो देवो महिम्नो नापरास्तुतिः अघोरान्ना परो मन्त्रो नास्ति तत्त्वं गुरो परम् दीक्षां तपस्तीर्थं ज्ञानं यागादिकाक्रिया महिम्नस्तव पाठस्य कलानार्हन्ति षोडशीम् कुसुमदशननामा सर्वगन्धर्वराज देवदेवस्य दास स खलु निजमहिम्नो भ्रष्ट एवास्य रोषात् स्तवन्वितमकार्षि दिव्यं महिम्नः सुरवरमुनिपूज्यं स्वर्गमोक्षैकहेतुम् पठति यदि मनुष्यः क्रान्तविरणान्यचेता व्रजति शिवसमीपं किन्नरैस्तूयमानः स्तवनमिदममोघं पुष्पदन्तप्रणीतम् श्रीपुष्पदन्तमुखपङ्कजनिर्गतेन स्तोत्रेण किल्बिषहरेण हरप्रियेण कण्ठस्थितेन पठितेन समाहितेन सुप्रीणितो भवति भूतपतिर्महेशः इत्येषा मयि पूजा श्रीमच्छङ्करपादयोः अर्पिता तेन देवेश प्रीयतां मे सदा शिवः इति श्रीपुष्पदन्तविरचितं शिवमहिम्नस्तोत्रं सम्पूर्णम् चिंता हर इससे रथ के शोभा नारी
करियो ने ही मिलकर बड़ी बजाने
शिव